मङ्गलात्मानं भाष्वन्तं वेदविग्रहं याज्ञवल्क्यं मुनिश्रेष्ठं जिष्णुं हरिहरप्रभं जितेन्द्रियं जितक्रोधं सदा ध्यानपरायणम् आनन्दनिलयं वन्दे योगानन्दमुनीश्वरं प्रणम्याद्यन्तिरमणिं योगीश्वरशिरोमणिं सर्वज्ञं याज्ञवल्क्यं तच्छिष्यं कात्यायनमुनिं वेदान्तवेद्यं गजलादमध्यं जयात्तारूपमनन्तरूपं श्रीयाज्ञवल्क्यं परिपूर्णं श्रीमद्गुरुं नित्यमहं नमामि। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विजये गौरोगिणां विजये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। ॐ समिद्धो अञ्जनकृतारं नदीनां कृतमग्ने मदो मत्पिन्वामानः वाजीवन् वाजिनं जातवेदो देवानां पक्षिप्रियमादधत्तम् हृदेनाञ्जन् सम्पतो देवयानां प्रजानन् वाच्ययेतु देवान् अनत्वा सप्ते प्रतिशस्त्रचन्दाग्रस्वधा तस्मै यजामानाय देवी ईत्यश्चादिवन्द्यश्च वाजिन्नासुश्चादिवेद्यश्च सप्ते अग्निष्वा देवेर्वसोभिस्तजोषा प्रीतं वह्निं वहतु जातवेगाः तीर्णं बलिः सुष्करीमादुषानोरुपृथुः प्रथामानं पृथिव्याम् देवेभिर्युतमदिति स्वजोषास्यो मन्त्रन् बाणासूभिते दधातो एतावूव सुभगा विश्वरूपा विपक्षोभिश्रयामाना उदातैः ऋष्वाशवी कवचशुम्भामाना द्वारो देवीषु प्रायणा भावन्तो अन्तरामित्रावरो नाचरन्ति मुखं यज्ञानामभिहं विधाने उषासा भाग्येषु हिरण्येषु शिल्पे ऋतस्य योना सरसारयामि प्रथमा भाग्यसरसिना सुवर्णा देवो पश्यन्तौ भुवानानि विश्वा अभिप्रयं चोदना वामिमाना होता राज्योदिप्रदिशा दिशन्ता आनो नित्यं भारती सूयामेतिलामनुजयन्ति तिस्रो देवीर्बलिगिरे दग्ध्यस्यो नग्ये सरस्वती स्वपा सत्त्वदन्तो ययिमे ध्यावा पृथिवी जनित्री रूपैरमीते तद्भुवानानि विश्वा